अथ श्रीमद्भागवतमहापुराणं स्कन्दं 3 अध्यायं 26 श्लोकास् 1 to 20। अथ षड्विंशोऽध्यायः। श्रीभगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यद्विदित्वा विमुच्येत पुरुषः प्रकृतैर्गुणैः। ज्ञानं निःश्रेयसार्थाय पुरुषस्यात्मदर्शनं यदाहुर्वर्णयेतत्ते हृदयग्रन्थिभेदनम्। अनादिरात्मा पुरुषो निर्गुणः प्रकृतेः परः प्रत्यग्धामा स्वयं ज्योतिः विश्वं येन समन्वितं। स एष प्रकृतिं सूक्ष्मां दैवीं गुणमयीं विभुः यदृच्छयैवोपगताम् अभ्यपद्यत लीलया। गुणैर्विचित्राः सृजतीं सरूपाः प्रकृतिं प्रजाः विलोक्य मुमुहे सद्यः स इह ज्ञानगूहया। एवं पराभिध्यानेन कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते। तदस्य संसृतिर्बन्धः पारतन्त्र्यं च तत्कृतं भवत्यकर्तुरीशस्य साक्षिणो निर्वृतात्मनः। कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परम्। देवहूतिरुवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तम ब्रूहि कारणयोरस्य सदसच्च यदात्मकम्। श्रीभगवानुवाच यत्तत् त्रिगुणमव्यक्तं नित्यं सदसदात्मकं प्रधानं प्रकृतिं प्राहुः अविशेषं विशेषवत्। पञ्चभिः पञ्चभिर्ब्रह्मा चतुर्भिर्दशभिस्तथा एतच्छतुर्विंशतिकं गणं प्राधानिकं विदुः। महाभूतानि पञ्चैव भूरापोऽग्निर्मरुन्नभः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे। इन्द्रियाणि दश श्रोत्रं त्वग्दृग्रसननासिकाः वाक्करौ चरणौ मेढ्रं पायुर्दशम उच्यते। मनोबुद्धिरहङ्कारः चित्तमित्यन्तरात्मकं चतुर्धा लक्ष्यते भेदो वृत्त्या लक्षणरूपया। एतावानेव सङ्ख्यातो ब्रह्मणः सगुणस्यः सन्निवेशो मया प्रोक्तो यः कालः पञ्चविंशकः। प्रभावं पौरुषं प्राहुः कालमेके यतो भयम् अहङ्कारविमूढस्य कर्तृः प्रकृतिमीयुषः। प्रकृतेर्गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टा यतः स भगवान् काल इत्युपलक्षितः। अन्तः पुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष सत्त्वानां भगवान् आत्ममायया। दैवात् क्षुभितधर्मिण्यां स्वस्यां योनौ परः पुमान् आधत्त वीर्यं सासूत महतत्त्वं हिरण्मयम्। विश्वमात्मगतं व्यञ्जन्
कूटस्थो जगदङ्कुरः स्वतेजसा पिबत्तीव्रम् आत्मप्रस्वापनं तमः। अथ श्रीमद्भागवतमहापुराणं स्कन्दं 3 अध्यायं 26 श्लोकास् 21-40। यत्तत् सत्त्वगुणं स्वच्छं शान्तं भगवतः पदं यदाहुर्वासुदेवाख्यं चित्तं तन्महदात्मकं स्वच्छत्वम् अविकारित्वं शान्तत्वमिति चेतसः वृत्तिभिर्लक्षणं प्रोक्तं यथापां प्रकृतिः परा महत्तत्त्वाद्विकुर्वाणात् भगवद्वीर्यसम्भवात् क्रियाशक्तिरहङ्कारः त्रिविधः समपद्यत वैकारिकस्तैजसश्च तामसश्च यतो भवः मनसश्चेन्द्रियाणां च भूतानां महताम् अपि सहस्रशिरसं साक्षात् यमनन्तं प्रचक्षते सङ्कर्षणाख्यं पुरुषं भूतेन्द्रियमनोमयं कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणं शान्तघोरविमूढत्वम् इति वा स्यादहङ्कृतेः वैकारिकाद्विकुर्वाणान् मनस्तत्त्वमजायत यत्सङ्कल्पविकल्पाभ्यां वर्तते कामसम्भवः यद्विदुर्ह्यनिरुद्धाख्यं हृषीकाणाम् अधीश्वरं शारदेन्दीवरश्यामं सम्राध्यं योगिभिः शनैः तैजसात्तु विकुर्वाणात् बुद्धितत्त्वम् अभूत्सति द्रव्यस्फुरणविज्ञानम् इन्द्रियाणाम् अनुग्रहः संशयोऽथ विपर्यासो निश्चयस्मृतिरेव च स्वाप इत्युच्यते बुद्धेः लक्षणं वृत्तितः पृथक् तैजसानीन्द्रियाण्येव क्रियाज्ञानविभागशः प्राणस्य हि क्रियाशक्तिः बुद्धेर्विज्ञानशक्तिता तामसाच्च विकुर्वाणाः भगवद्वीर्यचोदितात् शब्दमात्रम् अभूत्तस्मात् नभश्रोत्रं तु शब्दगम् अर्थाश्रयत्वं शब्दस्य द्रष्टुर्लिङ्गत्वमेव च तन्मात्रत्वं च नभसो लक्षणं कवयो विदुः भूतानां छिद्रदातृत्वं बहिरन्तरमेव च प्राणेन्द्रियात्मधिष्ण्यत्वं नभसो वृत्तिलक्षणं नभसः शब्दतन्मात्रात् कालगत्या विकुर्वतः स्पर्शो भवत् ततो वायुः त्वक्स्पर्शस्य च सङ्ग्रहः मृदुत्वं कठिनत्वं च शैत्यम् उष्णत्वमेव च एतत्स्पर्शस्य स्पर्शत्वं तन्मात्रत्वं नभस्वतः चालनं व्यूहनं प्राप्तिः नेतृत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणाम् आत्मत्वं वायोः कर्माभिलक्षणं वायोश्च स्पर्शतन्मात्रात् रूपं दैवेरितात् अभूत् समुत्थितं ततस्तेजः चक्षुरूपोपलम्भनं द्रव्याकृतित्वं गुणिता व्यक्तिसंस्थात्वमेव च
तेजस्त्वं तेजसः साध्वी रूपमात्रस्य वृत्तयः द्योतनं पचनं पानम् अदनं हिममर्दनं तेजसो वृत्तयस्त्वेताः शोषणं क्षुत्रुडेव च। अथ श्रीमद्भागवतमहापुराणं स्कन्दं 3 अध्यायं 26 श्लोकास् 41 to 55। रूपमात्राद्विकुर्वाणात् तेजसो दैवचोदितात् रसमात्रम् अभूत्तस्मात् अम्भो जिह्वा रसग्रहः कषायो मधुरस्तिक्तः कट्वं ल इति नैकधा भौतिकानां विकारेण रस एको विभिद्यते क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनं तापापनोदो भूयस्त्वम् अम्भसो वृत्तयस्त्विमाः रसमात्राद्विकुर्वाणात् अम्भसो दैवचोदितात् गन्धमात्रम् अभूत्तस्मात् पृथ्वीघ्राणस्तु गन्धगः करम्भपूतिसौरभ्य शान्तो ग्राम्लादिभिः पृथक् द्रव्यावयववैषम्यात् गन्ध एको विभिद्यते भावनं ब्रह्मणस्थानं धारणं सद्विशेषणं सर्वसत्त्वगुणोद्भेदः पृथिवीवृत्तिलक्षणं नभो गुणविशेषोऽर्थो यस्य तच्छ्रोत्रमुच्यते वायुर्गुणविशेषोऽर्थो यस्य तत् स्पर्शनं विदुः तेजो गुणविशेषोऽर्थो यस्य तच्चक्षुरुच्यते अम्भो गुणविशेषोऽर्थो यस्य तद्रसनं विदुः भूमेर्गुणविशेषोऽर्थो यस्य स घ्राण उच्यते परस्य दृश्यते धर्मो ह्यपरस्मिन् समन्वयात् अतो विशेषो भावानां भूमावेवोपलक्ष्यते एतान्यसंहत्य यदा महदादीनि सप्त वै कालकर्मगुणोपेतो जगदादिरुपाविशत् ततस्तेनानुविद्धेभ्यो युक्तेभ्योऽण्डम् अचेतनम् उत्थितं पुरुषो यस्मात् उदतिष्ठत् असौ विराट् एतदण्डं विशेषाख्यं क्रमवृद्धैर्दशोत्तरैः तोयादिभिः परिवृतं प्रधानेनावृतैर्बहिः यत्र लोकवितानोऽयं रूपं भगवतो हरेः हिरण्मयादण्डकोशात् उत्थाय सलिलेशयात् तमाविश्य महादेवो बहुधा निर्बिभेदखं निरभिद्यतास्य प्रथमं मुखं वाणी ततोऽभवत् वाण्यावन्निरथो नासे प्राणोतो घ्राणयेतयोः घ्राणाद्वायुरभिद्येताम् अक्षिणी चक्षुरेतयोः तस्मात् सूर्यो व्यभिद्येतां कर्णौ श्रोत्रं ततो दिशः। अथ श्रीमद्भागवतमहापुराणं स्कन्दं 3 अध्यायं 26 श्लोकास् 56 to 72। निर्बिभेदविराजस्त्वग् रोमश्मश्रवादयस्ततः तत ओषधयश्चासन् शिष्णं निर्बिभिदे ततः रेतस्तस्मादाप आसन्
निरभिद्यत वै गुदं गुदादपानो अपानाच्च मृत्युर्लोकभयङ्करः हस्तौ च निरभिद्येतां बलं ताभ्यां ततः स्वराट् पादौ च निरभिद्येतां गतिस्ताभ्यां ततो हरिः नाड्योऽस्य निरभिद्यन्त ताभ्यो लोहितम् लोहितमाभृतं नद्यस्ततः समभवन् उदरं निरभिद्यत क्षुत्पिपासे ततस्यातां समुद्रस्त्वेतयोरभूत् अथास्य हृदयं भिन्नं हृदयान्मन उत्थितं मनसश्चन्द्रमा जातो बुद्धिर्बुद्धेर्गिरां पतिः अहङ्कारस्ततो रुद्रः चित्तं चैत्यस्ततोऽभवत् ये ते ह्यभ्युत्थिता देवा नैवास्योत्थापने शकन् पुनराविविशुः खानि तमुत्थापयितुं क्रमात् वह्निर्वाचा मुखं भेजे नोदतिष्ठत्तदा विराट् घ्राणेन नासिके वायुः नोदतिष्ठत्तदा विराट् अक्षिणी चक्षुषादित्यो नोदतिष्ठत्तदा विराट् श्रोत्रेण कर्णौ च दिशो नोदतिष्ठत्तदा विराट् त्वचं रोमभिरोषद्यो नोदतिष्ठत्तदा विराट् रेतसा शिश्नमापस्तु नोदतिष्ठत्तदा विराट् गुदं मृत्युरपानेन नोदतिष्ठत्तदा विराट् हस्ताविन्द्रो बलेनैव नोदतिष्ठत्तदा विराट् विष्णुर्गत्यैव चरणौ नोदतिष्ठत्तदा विराट् नाडीर्नद्यो लोहितेन नोदतिष्ठत्तदा विराट् क्षुत्रुभ्याम् उदरं सिन्धुः नोदतिष्ठत्तदा विराट् हृदयं मनसा चन्द्रो नोदतिष्ठत्तदा विराट् बुद्ध्या ब्रह्मापि हृदयं नोदतिष्ठत्तदा विराट् रुद्रोऽभिमत्या हृदयं नोदतिष्ठत्तदा विराट् चित्तेन हृदयं चैत्यः क्षेत्रज्ञः प्राविशद्यदा विराट् तदैव पुरुषः सलिलादुदतिष्ठत यथा प्रसुप्तं पुरुषं प्राणेन्द्रियमनोधियः प्रभवन्ति विनायेन नोत्थापयितुमोजसा तमस्मिन् प्रत्यगात्मानं धिया योगप्रवृत्तया भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेये तत्त्वसमाम्नाये षड्विंशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।